ശ്രീ ശബരിമല അയ്യപ്പ അഷ്ടോത്തര ധ്യാനം അഷ്ടോത്തരശതാമാവലിന്തരം ശ്യാമളം കർപ്പൂരാഭിരാമവുഷം ബിംബാനനം ശ്രീദണ്ഡാകുശപാശൂലവില സത്പാണിം मदान्धद्वीपारूढं शत्रुविमर्दनं हृदि महाशास्तारमाद्यं भजे ॐ महाशास्ते नमः ॐ महादेवाय नमः महादेवसुदाय नमः ॐ हव्ययाय नमः ॐ लोककर्त्रे नमः ॐ लोकभर्त्रे नमः ॐ लोकहर्त्रे नमः ॐ परात्पराय नमः त्रिलोकरक्षकाय नमः ॐ ॐ तपसिने नमः ॐ भूतसैनिकाय नमः ॐ मन्त्रवेदिने नमः वेदिने नमः ॐ मारुताय नमः ॐ जगदीश्वराय नमः ॐ लोगाध्यक्षाय नमः ॐ अग्रण्ये नमः ॐ श्रीमते नमः प्रमेयपराक्रमाय नमः ॐ सिंहारूढाय नमः ॐ गजारूढाय नमः ॐ हयारूढय नमः ॐ महेश्वराय नमः धराय नमः ॐ अनर्घाय नमः ॐ नानाविद्याविचारदाय नमः ॐ नानारूपतराय नमः ॐ वीराय नमः ॐ नानाप्राणिनि नमः ॐ भूदेशाय नमः ॐ भूदिदाय नमः ॐ मुक्तिदाय नमः ॐ भुजङ्गाभरणोत्तमाय नमः ॐ इच्छुधन्निने नमः ॐ पुष्पबाणाय नमः ॐ महारूपाय नमः ॐ महाप्रभवे नमः ॐ मायादेवीसुदाय नमः ॐ मान्याय नमः ॐ महनीयाय नमः ॐ महागुणाय नमः ॐ महाशैवाय नमः ॐ महारुद्राय नमः ॐ वैष्णवाय नमः ॐ विष्णुपूजकाय नमः ॐ विघ्नेशाय नमः ॐ वीरभद्रेचाय नमः ॐ भैरवाय नमः ॐ षण्मुखप्रियाय नमः ॐ मेरुशृङ्गसमासीनाय नमः ॐ मुनिसम्भनिषेविताय नमः ॐ देवाय नमः ॐ भद्राय नमः ॐ जगन्नाथाय नमः ॐ गणनाथाय नमः ॐ गणेश्वराय नमः ॐ महायोगिने नमः ॐ महामायिने नमः ॐ महाज्ञानिने ॐ महास्थिराय नमः ॐ देवशास्त्रे नमः ॐ भूतशास्त्रे नमः ॐ भूतशास्त्रे नमः ॐ भीमहासपराक्रमाय नमः ॐ नागाराय नमः केशाय नमः ॐ व्योमकेशाय नमः ॐ सनातनाय नमः ॐ सगुणाय नमः ॐ निर्गुणाय नमः ॐ नित्याय नमः ॐ नित्यतृप्ताय नमः ॐ निराश्रयाय नमः ॐ लोकाश्रयाय नमः ॐ गिणाधीशाय नमः ॐ चतुष्षष्टिकलामयाय नमः ॐ त्रिगजुसामार्दर्भरूपिणे नमः ॐ मल्लकासुरभञ्जमनाय नमः ॐ त्रिमूर्तये नमः ॐ दैत्यमथनाय ृदये नमः ॐ पुरुषोत्तमाय नमः ॐ कालज्ञानिने नमः ॐ महाज्ञानिने नमः ॐ कामदाय नमः ॐ कमलेक्षणाय नमः ॐ कल्पवृक्षाय नमः ॐ महावृक्षाय नमः ॐ विद्यावृक्षाय नमः विभूदिदाय संसारतापविच्छेत्रे नमः ॐ पशुलोकभयङ्कराय नमः ॐ लोकहन्त्रे नमा, ॐ प्राणदात्रे नमा, ॐ परगर्भविभञ्जनाय नमा, ॐ सर्वशास्त्रार्थतत्त्वज्ञाय नमा, ॐ नीतिमते नमा, ॐ पापभञ्जनाय नमा, पुष्कलापूर्णा संयुक्ताय नमः ॐ परमात्मने नमः ॐ सदाङ्गदये नमः ॐ आनन्दादित्यसङ्काशाय नमः ॐ सुब्रह्मण्यानुजाय नमः ॐ बलिने नमः ॐ भक्तानुकम्पि नमः ॐ देवेशाय नमः ॐ भगवते नमः ॐ भक्तवत्सलाय नमः पूर्णा पुष्कलाम्बा समेत श्रीहरिहरपुत्रस्वामिने नमः स्वामीये शरणमयियपा